श्री गणेश शारद सद्गुरु मंगलमूर्तिभ्यो नमः। अथ सामवेदीय तल्वकार शाखांतर्गत छांदोग्योपनिषदि तृतीयोऽध्यायः। अथ प्रथमः खण्डः मधुविद्या। ॐ असौ वा आदित्यो देवमधु तस्य द्यौः एव तिरश्चीनवगंशः अन्तरिक्षम् अपूपः मरीचयः पुत्राः तस्य ये प्राञ्चो रश्मयः ताः एव अस्य प्राच्यो मधुनाड्यः ऋचः एव मधुकृतः ऋग्वेदः एव पुष्पं ताः अमृताः आपः तावाः एता ऋचः एतं ऋग्वेदम् अभ्यतपन् तस्याभितप्तस्य यशस्तेजः इन्द्रियं वीर्यम् अन्नाद्यगं रसो अजायत तद्व्यक्षरत् तदादित्यम् अभितो अश्रयत् तद्वा एतत् यदेतत् आदित्यस्य रोहितगं रूपम् इति तृतीयोऽध्यायस्य प्रथमः खण्डः। अथ तृतीयोऽध्यायस्य द्वितीयः खण्डः। अथ ये अस्य दक्षिणा रश्मयः ताः एव अस्य दक्षिणा मधुनाड्यो यजुगुंषि मधुकृतो यजुर्वेदः एव पुष्पं ताः अमृताः आपः तानि वा एतानि यजुगुंषि एतं यजुर्वेदम् अभ्यतपगं तस्याभितप्तस्य यशः तेजः इन्द्रियं वीर्यम् अन्नाद्यगं रसोऽजायत तद्व्यक्षरत् तत् आदित्यम् अभितोऽश्रयत् तद्वा एतत् यत् आदित्यस्य शुक्लगं रूपम् इति तृतीयोऽध्यायस्य द्वितीयः खण्डः। अथ तृतीयोऽध्यायस्य तृतीयः खण्डः। अथ ये अस्य प्रत्यञ्चो रश्मयः ताः एव अस्य प्रतीच्यो मधुनाड्यः सामानि एव मधुकृतः सामवेदः एव पुष्पं ताः अमृताः आपः तानि वा एतानि सामानि एतगं सामवेदम् अभ्यतपगं तस्याभितप्तस्य यशः तेजः इन्द्रियं वीर्यम् अन्नाद्यगं रसोऽजायत तद्व्यक्षरत् तत् आदित्यम् अभितः अश्रयत् तद्वा एतत् यदेतत् आदित्यस्य कृष्णगं रूपम् इति तृतीयोऽध्यायस्य तृतीयः खण्डः। अथ तृतीयोऽध्यायस्य चतुर्थः खण्डः। अथ ये अस्य उदञ्चः रश्मयः ताः एव अस्य उदीच्यो मधुनाड्यो अथर्वाङ्गिरसः एव मधुकृतः इतिहासपुराणं पुष्पं ताः अमृताः आपः ते वा एते अथर्वाङ्गिरसः एतत् इतिहासपुराणम् अभ्यतपगम् तस्य अभितप्तस्य यशः तेजः इन्द्रियं वीर्यम् अन्नाद्यगं रसोऽजायत तद्व्यक्षरत् तत् आदित्यम् अभितः अश्रयत् तद्वा एतत् यत् एतत् आदित्यस्य परः कृष्णं रूपम् इति तृतीयाध्यायस्य चतुर्थः खण्डः। अथ तृतीयोऽध्यायस्य पञ्चमः खण्डः। अथ ये अस्य ऊर्ध्वा रश्मयः ताः एव अस्य ऊर्ध्वा मधुनाड्यो गुह्याः एव आदेशा मधुकृतः ब्रह्म एव पुष्पं ताः अमृताः आपः ते वा एते गुह्या
आदेशाः एतद्ब्रह्म अभ्यतपगम् तस्य अभितप्तस्य यशः तेजः इन्द्रियं वीर्यम् अन्नाद्यं रसो अजायत तद्व्यक्षरत् तत् आदित्यम् अभितो अश्रयत् तद्वा एतत् यदेतत् आदित्यस्य मध्ये क्षोभतः इव देवा एते रसानां रसाः वेदाः हि रसाः तेषां एते रसाः तानि वा एतानि अमृतानाम् अमृतानि वेदाः हि अमृताः तेषाम् एतानि अमृतानि इति तृतीयोऽध्यायस्य पञ्चमः खण्डः। अथ तृतीयोऽध्यायस्य षष्ठः खण्डः। तत् यत्प्रथमम् अमृतम् तत् वसवः उपजीवन्ति अग्निना मुखेन न वै देवाः अश्नन्ति न पिबन्ति एतत्येव अमृतं दृष्ट्वा तृप्यन्ति ते एतदेव रूपम् अभिसंविशन्ति एतस्मात् रूपात् उद्यन्ति सः यः एतत् एवम् अमृतं वेद वसूनाम् एव एको भूत्वा अग्निना एव मुखेन एतद् एव अमृतं दृष्ट्वा तृप्यति सः एतत् एव रूपम् अभिसंविशति एतस्मात् रूपात् उदेति सः यावत् आदित्यः पुरस्तात् उदेत पश्चात् अस्तमेत वसूनाम् एव तावत् आधिपत्यगं स्वाराज्यं पर्येत इति तृतीयोऽध्यायस्य षष्ठः खण्डः। अथ तृतीयोऽध्यायस्य सप्तमः खण्डः। अथ यत् द्वितीयम् अमृतम् तत् रुद्राः उपजीवन्ति इन्द्रेण मुखेन न वै देवाः अश्नन्ति न पिबन्ति एतत् एव अमृतं दृष्ट्वा तृप्यन्ति ते एतत् एव रूपम् अभिसंविशन्ति एतस्मात् रूपात् उद्यन्ति सः यः एतत् एव अमृतं वेद रुद्राणाम् एव एको भूत्वा इन्द्रेण एव मुखेन एतत् एव अमृतं दृष्ट्वा तृप्यति सः एतत् एव रूपम् अभिसंविशति एतस्मात् रूपात् उदेति सः यावत् आदित्यः पुरस्तात् उदेत पश्चात् अस्तमेत द्विस्तावत् दक्षिणतः उदेत उत्तरतो अस्तमेत रुद्राणाम् एव तावत् आधिपत्यगं स्वाराज्यं पर्येत इति तृतीयोऽध्यायस्य सप्तमः खण्डः। अथ तृतीयोऽध्यायस्य अष्टमः खण्डः। अथ यत्तृतीयम् अमृतं तत् आदित्याः उपजीवन्ति वरुणेन मुखेन न वै देवाः अश्नन्ति न पिबन्ति एतत् एव अमृतं दृष्ट्वा तृप्यन्ति ते एतत् एव रूपम् अभिसंविशन्ति एतस्मात् रूपात् उद्यन्ति सः यः एतत् एवम् अमृतं वेद आदित्यानाम् एव एको भूत्वा वरुणेन एव मुखेन एतत् एव अमृतं दृष्ट्वा तृप्यति सः एतत् एव रूपम् अभिसंविशति एतस्मात् रूपात् उदेति सः यावत् आदित्यः दक्षिणतः उदेत उत्तरतः अस्तमेत द्विः तावत् पश्चात् उदेत पुरस्तात् अस्तमेत आदित्यानाम् एव तावत् आधिपत्यगं स्वाराज्यं पर्येत इति तृतीयोऽध्यायस्य अष्टमः खण्डः। अथ तृतीयोऽध्यायस्य नवमः खण्डः। अथ यच्चतुर्थम् अमृतं तन्मरुतः उपजीवन्ति सोमेन मुखेन न वै देवाः अश्नन्ति न पिबन्ति एतत् एव अमृतं दृष्ट्वा तृप्यन्ति ते एतत् एव रूपम् अभिसंविशन्ति एतस्मात् रूपात् उद्यन्ति स य एतत् एवम् अमृतं वेद
मरुताम् एव एकः भूत्वा सोमेन एव मुखेन एतत्येव अमृतं दृष्ट्वा तृप्यति सः एतत् एव रूपम् अभिसंविशति एतस्मात् रूपात् उदेति सः यावत् आदित्यः पश्चात् उदेत पुरस्तात् अस्तमेत द्विहितावत् उत्तरतः उदेत दक्षिणतः अस्तमेत मरुताम् एव तावत् आधिपत्यगं स्वराज्यं पर्येत इति तृतीयोऽध्यायस्य नवमः खण्डः। अथ तृतीयोऽध्यायस्य दशमः खण्डः। अथ यत् पञ्चमम् अमृतं तत्साध्याः उपजीवन्ति ब्रह्मणा मुखेन न वै देवाः अश्नन्ति न पिबन्ति एतत् एव अमृतं दृष्ट्वा तृप्यन्ति ते एतत् एव रूपम् अभिसंविशन्ति एतस्मात् रूपात् उद्यन्ति स यः एतत् एवम् अमृतं वेद साध्यानाम् एव एकः भूत्वा ब्रह्मणाः एव मुखेन एतत् एव अमृतं दृष्ट्वा तृप्यति सः एतत् एव रूपम् अभिसंविशति एतस्मात् रूपात् उदेति सः यावत् आदित्यः उत्तरतः उदेत दक्षिणतः अस्तमेत द्विहितावत् उदेत अर्वाक् अस्तमेत साध्यानाम् एव तावत् आधिपत्यगं स्वराज्यं पर्येत इति तृतीयोऽध्यायस्य दशमः खण्डः। अथ तृतीयोऽध्यायस्य एकादशः खण्डः। अथ ततः ऊर्ध्वः उदेत्य न एव उदेता नास्तमेत एकलः एव मध्ये स्तात उदेशः श्लोकः न वै तत्र न निम्लोच न उदीयाय कदाचन देवाः तेन इह सत्येन मा विराधिषि ब्रह्मणा इति न हवा अस्मा उदेति न निम्लोचति सकृद्दिवाः एव अस्मै भवति यः एताम् एवं ब्रह्मोपनिषदं वेद तत् ह एतत् ब्रह्मा प्रजापतयः उवाच प्रजापतिः मनवे मनुः प्रजाभ्यः तत् ह एतत् उद्दालकाय अरुणये ज्येष्ठाय पुत्राय पिता ब्रह्मा प्रोवाच इदं वावतज्येष्ठाय पुत्राय पिता ब्रह्मा प्रब्रूयात् प्रणायाय वा अन्तेवासिने न अन्यस्मै कस्मैचन यद्यपि अस्मै इमाम् अद्भिः परिगृहीताम् धनस्य पूर्णां दद्यात् एतत् एव ततो भूयः इति तृतीयोऽध्यायस्य एकादशः खण्डः। अथ तृतीयोऽध्यायस्य द्वादशः खण्डः। गायत्री उपासना। गायत्री वा इदगं सर्वं भूतं यदिदं किञ्च वाग्वै गायत्री वाग्वा इदगं सर्वं भूतं गायत्री च त्रायते च या वै सा गायत्री इयं वावसाया इयं पृथिवी अस्यागं हि इदं सर्वं भूतं प्रतिष्ठितम् एताम् एव न अतिशीयते या वै सा पृथिवी इयं वावसा यत् इदम् अस्मिन् पुरुषे शरीरम् अस्मिन् हि इमे प्राणाः प्रतिष्ठिताः एतत् एव नातिशीयन्ते यद्वै तत्पुरुषे शरीरम् इदं वावतत् यदिदम् अस्मिन् अन्तः पुरुषे हृदयम् अस्मिन् हि इमे प्राणाः प्रतिष्ठिताः एतत् एव नातिशीयन्ते सैषा चतुष्पदा षड्विधा गायत्री
तदेतत्रुचा अभ्यनोक्तम् तावानस्य महिमा ततो ज्यायागश्च पूरुषः पादोऽस्य सर्वा भूतानि त्रिपादस्यामृतं दिवि इति यद्वै तत् ब्रह्म इति इदं वाव तद्योऽयं बहिर्धा पुरुषात् आकाशः यो वै सः बहिर्धा पुरुषात् आकाशः अयं वाव सः यो अयम् अन्तः पुरुषः आकाशः यो वै सोऽन्तः पुरुषः आकाशः अयं वाव सः योऽयम् अन्तर्हृदय आकाशः तदेतत् पूर्णम् अप्रवर्ति पूर्णाम् अप्रवर्तिनीगं श्रियं लभते य एवं वेद इति तृतीयोऽध्यायस्य 12 खण्डः। अथ तृतीयोऽध्यायस्य 13 खण्डः। ऋषयो उपासना तस्य हवा एतस्य हृदयस्य पञ्चदेवऋषयः सह योऽस्य प्राङ् ऋषिः सः प्राणः तच्चक्षुः सः आदित्यः तत् तेजः अन्नाद्यम् इति उपासीत तेजस्वी अन्नादो भवति यः एवं वेद अथ यः अस्य दक्षिणः ऋषिः सः व्यानः तत्श्रोत्रगं सः चन्द्रमाः तत् श्रीः च यशश्च इति उपासीत श्रीमान् यशस्वी भवति य एवं वेद अथ यः अस्य प्रत्यङ्शुषिः सः अपानः सा वाक् सः अग्निः तत् ब्रह्मवर्चसम् अन्नाद्यम् इति उपासीत ब्रह्मवर्चस्वी अन्नादो भवति य एवं वेद अथ योऽस्योदंशुषिः सः समानः तन्मनः सः पर्जन्यः कीर्तिश्च व्युष्टिश्च इति उपासीत कीर्तिमान् व्युष्टिमान् भवति य एवं वेद अथ योऽस्योर्ध्वशुषिः सः उदानः सः वायुः सः आकाशः ओजश्च महश्च इति उपासीत तेजस्वी महस्वान् भवति य एवं वेद देव एते पञ्चब्रह्मपुरुषाः स्वर्गस्य लोकस्य द्वारपाः सह यः एतान् एवं पञ्चब्रह्मपुरुषान् स्वर्गस्य लोकस्य द्वारपान् वेद अस्य कुले वीरो जायते प्रतिपद्यते स्वर्गं लोकं यः एतान् एवं पञ्च ब्रह्मपुरुषान् स्वर्गस्य लोकस्य द्वारपान् वेद अथ यदतः परो दिवो ज्योतिः दीप्यते विश्वतः पृष्ठेषु सर्वतः पृष्ठेषु अनुत्तमेषु उत्तमेषु लोकेषु इदं वावतत् यदिदम् अस्मिन् अन्तः पुरुषे ज्योतिः तस्य एषा दृष्टिः यत्र एतत् अस्मिन् शरीरे सगं स्पर्शेन उष्णिमानं विजानाति तस्य एषा श्रुतिः यत्र एतत् कर्णावपि गृह्य निनदम् इव नदधु इव अग्नेः इव ज्वलत उपशृणोति तद्दृष्टञ्च श्रुतञ्च इति उपासीत चक्षुष्यः श्रुतो भवति य एवं वेद इति तृतीयोऽध्यायस्य 13 खण्डः। अथ तृतीयोऽध्यायस्य 14 खण्डः। चाण्डिल्यविद्या सर्वं खल्विदं ब्रह्म तज्जलानि इति शान्तः उपासीत अथ खलु क्रतुमयः पुरुषः यथा क्रतुः अस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति सः क्रतुं कुर्वीत मनोमयः प्राणशरीरो भारूपः
सत्यसङ्कल्पः आकाश आत्मा सर्वकर्मा सर्वकामः सर्वगन्धः सर्वरसः सर्वम् इदम् अभ्यात्तः अवाकी अनादरः एष मे आत्मान्तर्हृदये अणीयान् व्रीहेर्वा यवाद्वा सर्षपाद्वा श्यामाकाद्वा श्यामाकतण्डुलाद्वा एष मे आत्मान्तर्हृदये ध्यायान् पृथिव्याध्यायान् अन्तरिक्षाध्यायान् दिवो ध्यायान् येभ्यो लोकेभ्यः सर्वकर्मा सर्वकामः सर्वगन्धः सर्वरसः सर्वमिदम् अभ्यात्तः अवाकी अनादरः एष मे आत्मान्तर्हृदयः एतद् ब्रह्म एतम् इतः प्रेत्य अभिसम्भवितास्मीति यस्य स्यात् अद्धान विचिकित्सा अस्तीति स्म आह शाण्डिल्यः शाण्डिल्यः इति तृतीयोऽध्यायस्य चतुर्दशः खण्डः। अथ तृतीयोऽध्यायस्य पञ्चदशः खण्डः। अन्तरिक्षोदरः कोशो भूमिभुध्नो न जीर्यति दिशो हस्य स्रक्तयो द्यौः अस्य उत्तरं विलगम् सः एष कोशो वसुधानः तस्मिन् विश्वम् इदगम् श्रितम् तस्य प्राची दिग्जुहुर्नाम सहमाना नाम दक्षिणा राज्ञी नाम प्रतीची सुभूता नाम उदीची तासां वायुर्वत्सः सह यः एतम् एवं वायुं दिशां वत्सं वेद न पुत्ररोदगं रोदिति सोऽहम् एतम् एवं वायुं दिशां वत्सं वेद मा पुत्ररोदगं रुदम् अरिष्टं कोशं प्रपद्ये अमुना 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 प्राणं प्रपद्ये अमुना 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 भूः प्रपद्ये अमुना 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 भुवः प्रपद्ये अमुना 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 सुवः प्रपद्ये अमुना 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 सः यत् अवोचं प्राणं प्रपद्ये इति प्राणो वा इदगं सर्वं भूतं यदिदं किञ्च तं एव तत्प्राप्स्यसि अथ यत् अवोचं भूः प्रपद्ये इति पृथिवीं प्रपद्ये अन्तरिक्षं प्रपद्ये दिवं प्रपद्ये इति एव तत् अवोचम् अथ यत् अवोचं भुवः प्रपद्ये इति अग्निं प्रपद्ये वायुं प्रपद्ये आदित्यं प्रपद्ये इति एव तत् अवोचम् अथ यत् अवोचगं सुवः प्रपद्ये इति ऋग्वेदं प्रपद्ये यजुर्वेदं प्रपद्ये सामवेदं प्रपद्ये इति एव तत् अवोचम् इति तृतीयोऽध्यायस्य पञ्चदशः खण्डः। अथ तृतीयोऽध्यायस्य षोडशः खण्डः। आत्मयज्ञोपासना पुरुषो वाव यज्ञः तस्य यानि चतुर्विंशतिवर्षाणि तत्प्रातः सवनं चतुर्विंशति अक्षरा गायत्री गायत्रं प्रातः सवनं तद् अस्य वसवो अन्वायत्ताः प्राणाः वाव वसवः एते हि इदगं सर्वं वासयन्ति तं चेत् अस्मिन् वयसि किञ्चित् उपतपेत् सः ब्रूयात् प्राणाः वसवः इदं मे प्रातः सवनं माध्यन्दिनगं सवनम् अनुसन्तनुत इति माहं प्राणानां वसूनां मध्ये यज्ञो विलोप्स्येति
उत्थ एव ततः एति अगदः भवति अथ यानि चतुश्चत्वारिंशद्वर्षाणि तत् माध्यन्दिनगं सवनं चतुश्चत्वारिगं शदक्षरा त्रैष्टुभं माध्यन्दिनगं सवनं तदस्य रुद्राः अन्वायत्ताः प्राणाः वावरुद्राः एते हि इदगं सर्वगं रोदयन्ति तं चेत् अस्मिन् वयसि किञ्चित् उपतपेत् सः ब्रूयात् प्राणाः रुद्राः इदं मे माध्यन्दिनगं सवनम् तृतीयसवनम् अनुसन्तनुतेति माहं प्राणानागं रुद्राणां मध्ये यज्ञो विलोप्सीयेति उद्धैव ततः एत्यगदोह भवति अथ यानि अष्टाचत्वारिंशद्वर्षाणि तत्तृतीयसवनम् अष्टाचत्वारिंशदक्षरा जगति जागृतं तृतीयसवनम् तत् अस्य आदित्या अन्वायत्ता प्राणावाव आदित्या एते हि इदगं सर्वम् आददते तं चेत् अस्मिन् वयसि किञ्चित् उपतपेत् स ब्रूयात् प्राणावा आदित्याः इदं मे तृतीयसवनम् आयुः अनुसन्तनुत इति माहं प्राणानाम् आदित्यानां मध्ये यज्ञो विलोप्सीयेति उत्थ एव ततः एति अगदः यः एव भवति एतत् स्म वै तद्विद्वान् आह महिदासः ऐतरेयः सः किं मे एतत् उपतपसि यः अहम् अनेन न प्राश्यामि इति सः षोडशं वर्षशतम् अजीवत् प्राह षोडशं वर्षशतं जीवति य एवं वेद इति तृतीयोऽध्यायस्य षोडशः खण्डः अथ तृतीयोऽध्यायस्य सप्तदशः खण्डः दीर्घायुप्रदः यज्ञोपासना सः यत् अशिष्यति यत् पिपासति यत् न रमते ताः अस्य दीक्षाः अथ यत् अश्नाति यत् पिबति यत् रमते तत् उपसदैः एति अथ यत् हसति यत् जक्षति यत् मैथुनं चरति स्तुतशस्त्रैः एव तत् एति अथ यत् तपोदानम् आर्जवम् अहिंसा सत्यवचनम् इति ताः अस्य दक्षिणाः तस्मात् आहुः होष्यति असोष्ठेति पुनरुत्पादनम् एव अस्य तन्मरणम् एव अवबृधः तत्ह एतत् घोरः आङ्गिरसः कृष्णाय देवकी पुत्राय उक्त्वा उवाच अपिपासः एव सः बभूव सः अन्तवेलायाम् एतत्त्रयम् प्रतिपद्येत अक्षितमसि अच्युतम् असि प्राणसंशितम् असि इति तत्र एते द्वे रुचौ भवतः आत् इति प्रत्नस्य रेतसः उद्वयं तमसस्परिज्योतिः पश्यन्तः उत्तरगं स्वः पश्यन्तः उत्तरं देवं देवत्रा सूर्यम् आगन्मज्योतिः उत्तम इति ज्योतिः उत्तमम् इति तृतीयोऽध्यायस्य सप्तदशः खण्डः अथ तृतीयोऽध्यायस्य अष्टादशः खण्डः चतुष्पात् ब्रह्मोपासना मनः ब्रह्म इति उपासीत इति अध्यात्मम् अथ अधिदैवतम् आकाशो ब्रह्मेति उभयम् आदिष्टं भवति अध्यात्मं च अधिदैवतं च तत्येतच्चतुष्पात् ब्रह्म वाक्पादः प्राणः पादः
चक्षुः पादः श्रोत्रं पादः इति अध्यात्मम् अथ अधिदैवतम् अग्निः पादः वायुः पादः आदित्यः पादः दिशः पादः इति उभयम् एव आदिष्टं भवति अध्यात्मं च एव अधिदैवतं च वाक् एव ब्रह्मणः चतुर्थः पादः सः अग्निना ज्योतिषा भाति च तपति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन य एवं वेद प्राणः एव ब्रह्मणः चतुर्थः पादः सः वायुना ज्योतिषा भाति च तपति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन य एवं वेद चक्षुः एव ब्रह्मणः चतुर्थः पादः सः आदित्येन ज्योतिषा भाति च तपति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन य एवं वेद श्रोत्रम् एव ब्रह्मणः चतुर्थः पादः सः दिग्भ्यः ज्योतिषा भाति च तपति च तपति च कीर्त्या यशसा ब्रह्मवर्चसेन य एवं वेद इति तृतीयोऽध्यायस्य अष्टादशः खण्डः अथ तृतीयोऽध्यायस्य एकोनविंशः खण्डः आदित्यब्रह्म उपासना आदित्यः ब्रह्म इति आदेशः तस्य उपव्याख्यानम् असत् एव इदम् अग्रे आसीत् तत्सत् आसीत् तत्समभवत् तदाण्डं निरवर्तत तत्संवत्सरस्य मात्राम् अशयत तत् निरभिद्यत ते आण्डकपाले रजतञ्च सुवर्णञ्च अभवताम् तत् यत् रजतगं सा इयं पृथिवी यत् सुवर्णगं सा द्यौः यत् जरायुः ते पर्वताः यत् उल्बगं सह मेघो नीहारो या धमनयस्ता नद्यो यत् वास्ते इयम् उदकगं सह समुद्रः अथ यत् तत् अजायत सः असौ आदित्यः तं जायमानं घोषाः उलूलवः अनु उदतिष्ठन् सर्वाणि च भूतानि सर्वे च कामाः तस्मात् तस्य उदयं प्रति प्रत्यायनं प्रतिघोषा उलूलवः अनु उत्तिष्ठन्ति सर्वाणि च भूतानि सर्वे च कामाः सह यः एतम् एवं विद्वान् आदित्यं ब्रह्म इति उपास्ते अभ्योषो हा यत् एनगं साधवो घोषा आच गच्छेयुः उप च निम्रेडेरन् इति तृतीयोऽध्यायस्य एकोनविंशः खण्डः इति तृतीयोऽध्यायः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम्